knowledge. Understand? Yesterday I have shared 3 documents that could be of help. Very good, very good. You know, in fact, I saw the mantras also. It timely you given that. Thank you, Prabhupada. First I missed it, then later on I understood what it is. Right. Thank you. Thank you. Suklam Bharadaram Vishnum Sajivarnam Chaturpujam Prasanna Dhyayet Sarva Vignopasantaye Apatavam Mahattaram Dataram Sarvasampatam Lokabhiramam Sriramam Bhuyo Bhuyo Namamiham Artha Namati Hantaram Pitanam Pitinasanam Dushatam Kala Dantantam Ramachandram Namamiham Manojjabam Marutulya Vegham Jitendriyam Buddhimadam Varishtam Vadatmajam Manarayudamukyam Shiramadutam Srasanamami Kujantam Ramarameti Maturam Maturaksharam Arukya Kavita Shakam Bande Valmiki Kokilam Charitam Raghunathasya Satakodi Pravistaram Ekaikam Aksharam Pumsam Mahapatakanashanam Iti Ramayane Adikavye Sundarakande Chaturdasha Sargaha. We will just go for the recitation now. अथ चतुर्दशः सर्गः समूहूर्तमिव ध्यात्वा मनसा चाधिगम्यताम् अवप्लुतो महातेजाः प्राकारस्य वेश्मनः स तु संहृष्ट सर्वाङ्गः प्राकारस्थो महाकपिः पुष्पिताग्रान् वसन्तादौ ददर्श विविधान् द्रुमान् सालानशोकान् भव्यांश्च चम्पकांश्च सुपुष्पितान् उद्दालकान् नागवृक्षांश्च्यूतान् कपिमुखानपि अथाम्रवणसञ्छन्नां लताशतसमावृतां ज्यामुक्तैव नाराचः पुप्लुवे वृक्षवाटिकां स प्रविश्य विचित्रां तां विहगैरभिनादितां राजतैः काञ्चनैश्चैव पादपैः सर्वतो वृतां विहगैर्मृगसङ्घैश्च विचित्रां चित्रकाननां पुरितादित्यसङ्काशां ददर्श हनुमान् कपिः वृतां नानाविधैर्वृक्षैः पुष्पोपगफलोपगैः कोकिलैर्भृङ्गराजैश्च मत्तैर्नित्यनिषेवितां प्रहृष्टमनुजे काले मृगपक्षिसमाकुरे मत्तबर्हिणसङ्घुष्टां नानाद्विजगणायुतां मार्गमाणो वरारोहां राजपुत्रीमनिन्दितां सुखप्रसुप्तान् विहगान् बोधयामास वानरः उत्पतद्भिर्द्विजगणैः पक्षैः सालाः समाहताः अनेकवर्णा विविधा मुमुचुः पुष्पवृष्टयः पुष्पावकीर्णः शिशुभे हनुमान् मारुतात्मजः अशोकवनिका मध्ये यथा पुष्पमयो गिरिः दिशः सर्वाः प्रधावन्तं वृक्षषण्डगतं कपिं दृष्ट्वा सर्वाणि भूतानि वसन्त इति मेनिरे वृक्षेभ्यः पतितैः पुष्पैरवकीर्णा पृथग्विधैः रराजवसुधा तत्र प्रमदेव विभूषिता तरस्विना ते तरवस्तरसाभिप्रकम्पिताः कुसुमानि विचित्राणि ससृजुः कपिना तदा निर्धूतपत्रशिखराः शीर्णपुष्पफलाद्रुमाः निक्षिप्तवस्त्राभरणा धूर्ता इव पराजिताः हनुमता वेगवता कम्पितास्तेन गोत्तमाः पुष्पपर्णफलान्याशु मुमुचुः पुष्पशालिनः विहङ्गसङ्घैर्हीनास्ते स्कन्धमात्राश्रयाद्रुमाः बभूवुरगमाः सर्वे मारुतेनेव निर्धुताः निर्धूतकेशी युवतिर्यथा मृदितवर्णका निष्पीतशुभदन्तोष्ठीनखैर्दन्तैश्च वीक्षता तथा लाङ्गूलहस्तैश्च चरणाभ्याञ्च मर्दिता बभूवाशोकवनिका प्रभग्नवरपादपा महालतानां दामानि व्यधमत्तरसा कपिः यथा प्रावृषिविन्ध्यस्य मेघजालानि मारुतः स तत्र मणिभूमीश्च राजतीश्च मनोरमाः तथा काञ्चनभूमीश्च ददर्श विचरन् कपिः
स्वापीश्च विविधाकाराः पूर्णाः परमवारिण महार्हैर्मणिसोपानैरुपपन्नास्ततस्ततः मुक्ता प्रवालसिकताः स्फाटिकान्तरकुट्टिमाः काञ्चनैस्तरुभिश्चित्रैस्तीरजैरुपशोभिताः फुल्लपद्मोत्पलवनाश्चक्रवाकोपकूजिताः नद्यूहऋतसङ्घुष्टा हंससारसनादिताः दीर्घाभिर्द्रुमयुक्ताभिः सरिद्भिश्च समन्ततः अमृतोपमतोयाभिः शिवाभिरुपसंस्कृताः लताशतैरवतताः सन्तानकुसुमावृताः नानागुल्मावृतघनाः करवीरवृतान्तराः ततोऽम्बुधरसङ्काशं प्रवृद्धशिखरं गिरिं विचित्रकूटं कूटैश्च सर्वतः परिवारितं शिलागृहैरवततं नानावृक्षैः समावृतं ददर्श हरिशार्दूलो रम्यं जगति पर्वतं ददर्श चनगात् तस्मान् नदीं निपतितां कविः अङ्कादिव समुत्पत्य प्रियस्य पतितां प्रियां जले निपतिताग्रैश्च पादपैरुपशोभितां वार्यमाणामिव क्रुद्धां प्रमदां प्रियबन्धुभिः पुनरावृत्ततोयाञ्च ददर्श स महाकविः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थितां तस्यादूरात् सपत्न्यो नानाद्विजगणायुताः ददर्श हरिशार्दूलो हनुमान् मारुतात्मजः कृत्रिमां दीर्घिकाञ्चापि पूर्णां शीतेन वारिणा मणिप्रवारसोपानां मुक्तासिकतशोभितां विविधैर्मृगसङ्घैश्च विचित्रां चित्रकाननां प्रासादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणा काननैः कृत्रिमैश्चापि सर्वतः समलङ्कृताम् एकेचित्पादपास्तत्र पुष्पोपगफलोपगाः सच्छस्त्राः सवितर्तीकाः सर्वे संवर्णवेदिकाः लताप्रतानैर्बहुभिः पर्णैश्च बहुभिर्वृतां काञ्चनीं शिंशुपामेकां ददर्श हनुमान् कविः वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः सोपश्यत् भूविभागांश्च गर्तप्रस्रवणानि च सुवर्णवृक्षाणापरान् ददर्श शिखिसन्निभान् तेषां द्रुमाणां प्रभया मेरोरिव दिवाकरः अमन्यत तदा वीरः काञ्चनोऽस्मीति वानरः तां काञ्चनैस्तरुगणैर्मारुतेन च वीजितां किङ्किणीशतनिर्घोषां दृष्ट्वा विस्मयमागमत् सपुष्पिताद्रां रुचिरां तरुणाङ्कुरपल्लवां तामारुह्य महाबाहुः शिंसुतां पर्णसंवृताम् इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इतश्चेतश्च दुःखार्तां सम्पतन्तीं यदृच्छया अशोकवनिकाचेयं दृढं रम्या दुरात्मनः चम्पकैश्चन्दनैश्चापि बकुलैश्च विभूषिता इयञ्च नलिनी रम्या द्विजसङ्घर्षेविता इमां सा राममहिषी नूनमेष्यति जानकी सा रामा राममहिषी राघवस्य प्रिया सती वनसञ्चारकुशला नूनमेष्यति जानकी अथवा मृगशाभाक्षी वनस्यास्य विचक्षणा वनमेष्यति सार्येह रामचिन्तानुकर्षिता रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासे रता नित्यमेष्यते वनचारिणी वनेचराणां सततं नूनं स्पृहयते पुरा रामस्य दयिता भार्या जनकस्य सुता सती सन्ध्याकालवनाश्यामा ध्रुवमेष्यति जानकी नदीं चेमां शिवजलां सन्ध्यार्थे वरवर्णिनी तस्याश्चाप्यनुरूपेयमशोकवनिका शुभा शुभाया पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता यदि जीवति सा देवी ताराधिपनिभानना आगमिष्यति सावस्यमिमां शिवजलां नदीम् एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम् अवेक्षमाणश्च ददर्श सर्वं सुपुष्पिते पर्णघने निलीनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 14 सर्गः। अथ 14 सर्गः। अथ 15 सर्गः।
सवीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीम् अवीक्षमाणश्च महीं सर्वां तामन्ववैक्षत सन्तानकलताभिश्च पादपैरुपशोभितां दिव्यगन्धरसोपेतां सर्वतः समलङ्कृतां तां सनन्दनसङ्काशां मृगपक्षिभिरावृतां हर्म्यप्रासादसम्बाधां कोकिलाकुलनिस्वनां काञ्चनोत्पलपद्माभिर्वापीभिरुपशोभितां बह्वासनकुथोपेतां बहुभूमिगृहायुतां सर्वर्तुकुसुमैरम्यां फलवद्भिश्च पादपैः पुष्पितानामशोकानां श्रिया सूर्योदयप्रभां प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत निष्पत्रशाखां विहगैः क्रियमाणामिवासकृत् विनिष्पतद्भिः शतशिस्त्रैः पुष्पावतंसकैः आमूलपुष्पनिखितैरशोकैः शोकनाशनैः पुष्पभारादिभारैश्च स्पृशद्भिरिव मेदिनीम् कर्णिकारैः कुसुमितैः किंशुकैश्च सुपुष्पितैः सदेशः प्रभया तेषां प्रदीप्त इव सर्वतः पुन्नागाः सप्तपर्णाश्च चम्पकोद्दालकास्तथा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः शातकुम्भरिभाः केचिदग्निशिखोपमाः नीलाञ्जननिभाः केचिद्दग्राशोकाः सहस्रशः नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतं द्वितीयमिव चाकाशं पुष्पज्योतिर्गणायुतं पुष्परत्नशतैश्चित्रं पञ्चमं सागरं यथा सर्वर्तुपुष्पैर्निचितं पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानं रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहं पुण्यगन्धं मनोरमं शैलेन्द्रमिव गन्धाढ्यं द्वितीयं गन्धमादनम् अशोकवनिकायां तु तस्यां वानरपुङ्गवः स ददर्शाविदूरस्थं चैत्यप्रासादमुच्छ्रितं मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डुरं प्रवालकृतसोपानं तप्तकाञ्चनवेदिकं मुष्णन्तमिव चक्षुंषि द्योतमानमिव श्रिया विबलं प्रांशुभावत्वा दुर्लिखन्तमिवाम्बरम् ततो मलिनसंवीतां राक्षसीभिः समावृताम् उपवासकृशां दीनां निःश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखाभिवामलां मन्दं प्रक्षायमानेन रूपेण रुचिरप्रभां विनद्धां धूमजालेन शिखाभिविभावसोः पीतेनैकेन संवीतां क्लिष्टेनोत्तमवाससा सपङ्कामनलङ्कारां विपद्मामिव पद्मिनीं व्रीलितां दुःखसन्तप्तां परिम्लानां तपस्विनीं ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीं दीनां वृषाम् अनशनेन च शोकध्यानपरां दीनां नित्यं दुःखपरायणां प्रियञ्जनमपश्यन्तीं पश्यन्तीं राक्षसीगणं स्वगणेन मृगीं हीनां श्वगणाभिवृतामिव नीलनागाभया वेण्या जघनं गतयैकया नीलया नीलदापाये वनराज्यामहीमिव सुखार्हां दुःखसन्तप्तां व्यसनानामकोविदां तां समीक्ष्य विशालाक्षीमधिकं मलिनां कृशां तर्कयामास सीतेति कारणैरुपवादिभिः ह्रियमाणा तदा तेन रक्षसा कामरूपिणा यथा रूपा हि दृष्टा वै तथा रूपेयमङ्गना पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां कुर्वन्तीं प्रभया देवीं सर्वा विरादिशः तां नीलकेशीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठितां सीतां पद्मपलाशाक्षीं मन्मथस्य रतिं यथा इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनां नियतामिव तापसीं निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव शोकजालेन महता विततेन राजतीं संसक्तां धूमजालेन शिखामिव विभावसोः तां स्मृतिमिव सन्दिग्धां बुद्धिं निपतितामिव विहतामिव च श्रद्धाम् आशां प्रतिहतामिव सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव अभूतेनापवादेन कीर्तिं निपतितामिव
रामोपरोधव्यथितां रक्षोहरणकर्षिताम् अबलां मृगशादाक्षीं वीक्षमाणां ततस्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्राक्षिपक्ष्मणा वदनेनाप्रसन्नेन निःश्वसन्तीं पुनः पुनः मलपङ्कधरां दीनां मण्डनार्हाममण्डितां प्रभां नक्षत्रराजस्य कालमेघैरिवावृतां तस्य तन्निधिः बुद्धिर्बहुः सीतां निरीक्ष्यतु आम्नायानामयोगेन विद्यां प्रसिद्धिरामिव दुःखेन बुबुधे सीतां हनुमाननलङ्कृतां संस्कारेण यथा हीनां वाचमर्थान्तरङ्गतां तां समीक्ष्य विशालाक्षीं राजपुत्रीमनिन्दितां तर्कयामास सीतेति कारणैरुपपादिभिः वैदेह्यायानि चाङ्गेषु तदा रामोऽन्वकीर्तयत् तान्याभरणजालानि शाखाशोभीन्यलक्षयत् सुकृतौ कर्णवेष्टौ च श्वदंष्ट्रौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरयुक्तत्वात् तथा संस्थानवन्ति च तान्येवैतानि मन्येऽहं यानि रामोऽन्वकीर्तयत् तत्र यान्यवहीनानि तान्यहं नोपलक्षये यान्यस्यानावहीनानि तानीमानि न संशयः पीतं कनकपट्टाभं स्रस्तं तद्वसनं शुभम् उत्तरीयं नगासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि च मुक्षानि दृष्टानि धरणीतले अनयैवापविद्धानि स्वरवन्ति महान्ति च इदं चिरगृहीतत्वात् वसनं कृष्णवत्तरं तथापि नूनं तद्वर्णं तथा श्रीमद्यथेतरत् इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया Recitation has stopped. Yeah. Ramchandran, it is, I think connection is gone. Connection is gone. Oh, connection is gone. Okay. Okay. अस्यादेव्या यथारूपमङ्गप्रत्यङ्गसौष्ठवम् रामस्य च यथारूपं तस्येयमसिते क्षण अस्यादेव्या मनस्तस्मिन् सुतस्य चास्यां प्रतिष्ठितम् येनेयं स च धर्मात्मा मुहूर्तमपि जीवति दुष्करं कृतवान् रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहं न शोकेनावसीदति दुष्करं कुरुते रामो यैमां मत्तकाशिनीं सीतां विना महाबाहुर्मुहूर्तमपि जीवति एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामं प्रशंस च तं प्रभुम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे Voice blocked. अथ षोडशः सर्गः प्रशस्यतु प्रशस्तव्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्तापरो भवत् समुहूर्तमिव ध्यात्वा बाष्पर्याकुले क्षणः सीतामाश्रित्य तेजस्वी हनुमान् विललापः मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः नात्यर्थं क्षुभ्यते देवी गङ्गेव जलदागमे तुल्यशीलवयोवृत्तां तुल्याभिजनलक्षणां राघवोर्हति वैदेहीं तं चेयमसिते क्षणा तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियं जगाम मनसा रामं वचनं चेदमब्रवीत् अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः रावणप्रतिमो वीर्ये कबन्धश्च निपातितः विराधश्च हतः संख्ये राक्षसो भीमविक्रमः
वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः 14,000 रक्षसां भीमकर्मणां निहतानि जनस्थाने शरैरग्निशिखोपमैः खरश्च निहतः संख्ये त्रिशिराश्च निपातितः दूषणश्च महातेजा रामेण विदितात्मना ऐश्वर्यं वानराणाञ्च दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकसत्कृतम् सागरश्च मयाक्रान्तः श्रीमान् नदनदीपतिः अस्या हेतोर्विशालाक्ष्याः पुरी चेयं निरीक्षिता यदि रामः समुद्रां तां मेदिनीं परिवर्तयेत् अस्याः कृते जगच्चापि युक्तमित्येव मे मतिः राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम् इयं सा धर्मशीलस्य मैथिलस्य महात्मनः सुता जनकराजस्य सीता भर्तृदृढव्रता उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते पद्मरेणुनिभैः कीर्णा शुभैः केदारपांसुभिः विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः इयं सा दयिता भार्या The voice is broken. भ्रष्टः पुनः प्राप्येव मेदिनीम् कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयत्यात्मनो देहं तत्समागमकाङ्क्षिणी नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमान् एकस्थहृदया नूनं राममेवानुपश्यति भर्ता नाम परं नार्या भूषणं भूषणादपि एषा तु रहिता तेन भूषणार्हा न शोभते दुष्करं कुरुते रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहं न दुःखेनावसीदति इमामसितकेशां तां शतपत्रनिभेक्षणाम् सुखार्हां दुःखितां दृष्ट्वा ममापि व्यजितं मनः क्षितिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणाभ्याम् सा राक्षसीभिर्विकृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले हिमहतनलिनीव नष्टशोभा व्यसनपरम्परया निपीड्यमाना सहचररहितेव चक्रवाकी जनकसुता कृपणां दशां प्रपन्ना अस्या हि पुष्पावनताग्रशाखाः शोकं दृढं वै जनयन्त्यशोकाः हिमौयपायेन च मन्दरश्मिरभ्युत्थितो नैकसहस्ररश्मिः इत्येवमर्थं कपिरन्ववेक्ष्य सीतेयमित्येव निविष्टबुद्धिः संसृत्य तस्मिन्निषसादवृक्षे बलीहरीणामृषभस्तरस्वी
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 16 सर्गः। अथ 17 सर्गः। ततः कुमुदषण्डाभो निर्मलो निर्मलं स्वयं प्रजगामनभश्चन्द्रो हंसो नीलमिवोदकम् साचिव्यमिव कुर्वन् सप्रभया निर्मलप्रभः चन्द्रमा रश्मिभिः शीतैः सिषेवे पवनात्मजम् सददर्श ततः सीतां पूर्णचन्द्रनिभाननां शोकभारैरिव न्यस्तां भारैर्नावमिवाम्भसि दिदृक्षमाणो वैदेहीं हनुमान् मारुतात्मजः सददर्शाविदूरस्था राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णाञ्च कर्णप्रावरणां तथा अकर्णां शङ्कुकर्णाञ्च मस्तकोच्छ्वासनासिकाम् अतिकायोत्तमाङ्गीञ्च तनुदीर्घशिरोधरां ध्वस्तकेशीं तथा केशीं केशकम्बलधारिणीं लम्बकर्णललाटाञ्च लम्बोदरपयोधरां लम्बोष्ठीं चुबुकोष्ठीं च लम्बास्यां लम्बजानुकाम् ह्रस्वां दीर्घां तथा कुब्जां विकटां वामनां तथा कराळां भुग्नवक्त्रां च पिङ्गाक्षीं विकृताननां विकृताः पिङ्गळाः कालीः क्रोधनाः कलहप्रियाः कालायसमहाशूलकूटमुद्गरधारिणीः वराहमृगशार्दूलमहिषाज शिवामुखीः गजोष्ट्रहयपादीश्च निघातशिरसोपराः एकहस्तैकपादाश्च खरकर्ण्यश्वकर्णिकाः गोकर्णीर्हस्तिकर्णीश्च हरिकर्णीस्तथा पराः अनासा अतिनासाश्च तिर्यङ्नासा विनासिकाः गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः हस्तिपादा महापादा गोपादाः पादचूलिकाः अतिमात्रशिरोग्रीवा अतिमात्रकुचोदरीः अतिमात्रास्य नेत्राश्च दीर्घजिह्वानखास्तथा अजामुखीर्हस्तिमुखीर्गोमुखीः सूकरीमुखीः हयोष्ट्रखरवक्त्राश्च राक्षसीर्घोरदर्शनाः शूलमुद्गरहस्ताश्च क्रोधनाः कलहप्रियाः कराळा धूम्रकेशीश्च राक्षसीर्विकृताननाः पिबन्ति सततं पानं सदा मांससुराप्रियाः मांसशोणितदिग्धाङ्गीर्मांसशोणितभोजनाः ताददर्श कपिश्रेष्ठो रोमहर्षणदर्शनाः स्कन्धवन्तमुपासीनाः परिवार्य वनस्पतिम् तस्याधस्ताच्च तां देवीं राजपुत्रीमनिन्दिताम् लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजाम् निष्प्रभां शोकसन्तप्तां मलसङ्कुलमूर्धजां क्षीणपुण्यां च्युतां भूमौ तारां निपतितामिव चारित्रव्यपदेशाढ्यां भर्तृदर्शनदुर्गतां भूषणैरुत्तमैर्हीनां भर्तृवात्सल्यभूषणाम् राक्षसाधिपसंवृद्धां बन्धुभिश्च विनाकृतां व्यूथां सिंहसंवृद्धां बद्धां गजवधूमिव चन्द्ररेखां पयोदां ते शारदाभ्रैरिवावृतां क्लिष्टरूपां संस्पर्शादयुक्तामिव वल्लकीं
सीतां भर्तृवशे युक्ताम् अयुक्तां राक्षसी वशे अशोकवनिका मध्ये शोकसागरमाप्लुताम् ताभिः परिवृतां तत्र सग्रहामिव रोहिणीं ददर्श हनुमान् देवीं लतामकुसुमामिव सामलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता मृणाली पङ्कदिग्धेव विभाति न विभाति च मलिनेन तु वस्त्रेण परिक्लिष्टेन भामिनीं संवृतां मृगशाभाक्षीं ददर्श हनुमान् कपिः तां देवीं दीनवदनामदीनां भर्तृतेजसा रक्षितां स्वेन शीलेन सीतामसितलोचनाम् तां दृष्ट्वा हनुमान् सीतां मृगशापनिभेक्षणां मृगकन्यामिव त्रस्तां वीक्षमाणां समन्ततः दहन्तीमिव निःश्वासैर्वृक्षान् पल्लवधारिणः सङ्घातमिव शोकानां दुःखस्योर्मिमिवोत्थिताम् तां क्षमां भक्ताङ्गीं विनाभरणशोभिनीं प्रहर्षमतुलं लेभे मारुतिः प्रेक्ष्य मैथिलीम् हर्षजानि च सोऽश्रूणि तां दृष्ट्वा मतिरेक्षणां मुमोच हनुमांस्तत्र नमश्चक्रे च राघवम् नमस्कृत्वा च रामाय लक्ष्मणाय च वीर्यवान् सीता दर्शन संहृष्टो हनुमान् संवृतोऽभवत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये सुन्दरकाण्डे 17 सर्गः। स्वस्ति प्रजाप्त परिपालयन्तां न्यायेन मार्गेण महीमहीं सा गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्यन्ति पृथिवी तच्चालिनी तेषोऽयं शोभरहितो ब्रह्मणाः सन्तु निर्भयाः लाभस्तेषां जयस्तेषां कुलस्तेषां पराजयः येषाम् इन्दिवरिष्यामो हृदयस्थो जनार्दनः। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः। मंगलम कौसलेन्द्राय महनीयज्ञाब्दीय चक्रवर्ती तनुजाय सर्वमाय मंगलम। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा अनुष्कृते स्वभावात् करोमि यत् सकलं परस्मै नारायणाय च समर्पयामि। Now we will continue with our small